स्वस्ति नस्तारक्षो अरिष्टानेमि स्वस्ति नो बृहस्पतिर्दधातु बृहस्पा मारुतः वृष्णिमातरः सुखं यावानो विदते पूजन्मयः अग्निर्दिवा मानवः सूरचक्षसो विश्वेरो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाचभिः यजत्राः अस्थिरैरङ्गैः अतुष्टवाग्गुंसस्तनुभिरजसे मयि देवहितं जरायुः शतमिन्नु शरदो यन्ति देवा यत्र नश्चक्रजरसन्तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यादिरिगतायुरगन्तो अदितिरजौरदितिरन्तरिक्षमदितिरमाता सपित सपत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनिष्वं मा दीर्घ